पुरत्परानन्दरसात्मकेन त्वया समासादितभोगलीलाः असीममानन्दभरं प्रपन्नाः महान्तमापुर्मधमम्बुजक्षः निलीयते सौ महिमय्यमायं रमापतिर्विश्वमनोभिरामः इति स्म सर्वः कलिदाभिमानाः निरीक्ष्य गोविन्दतिरोहितो भूः राधाभिधां तावदजातगर्वा अतिप्रियां गोपवधूं मुरारे भवानुपादाय गतो विदूरं तया सह स्वैरविहारकारी तिरोहिते तत्त्वयि जाततापाः समं समेदः कमलायताक्षः वने वने त्वां परिमार्गयन्त्यः विषादमापुर्भगवन्नपारम् हा छूत हा चम्पककर्णिकार हा मल्लिके मालतिबालवल्यः किं वीक्षितो नो हृदयैकचोरः इत्यादिता त्वत्प्रवणा विलेपुः निरीक्षितोऽयं सखि पङ्कजाक्षः पुरो ममेति आकुलमालपन्ति त्वां भावना सक्षुषि वीक्ष्य काचित् तापं सखीनां द्विगुणी चकार तदात्मिकास्ता यमुना तटान्ते तवानुचक्रुः किल चेष्टितानि विचित्य भूयोऽपि तथैव मानात् त्वया वियुक्तां ददृशुश्चराधां ततः समं ता विपिने समन्तात् तमोवतारावधि मार्गयन्त्यः पुनर्विमिश्रा यमुना तटान्ते वृषं विलेपुश्च जगुर्गुणांस्ते तथा व्यथा आसङ्कुलमानसानां व्रजाङ्गनानां करुणैकसिन्धो जगत्त्रयी मोहनमोहनात्मा त्वं प्रादुरासि अयि मन्दहासि सन्दिग्धसन्दर्शन आत्मकान्तं त्वां वीक्ष्य तन्व्यः सहसा तदानीं किं किं न चक्रुप्रमदादिभारात् सत्त्वं गदात् पालय मारुतेश सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।